शृणु वत्स प्रवक्ष्यामि आद्यास्तोत्रं महाफलं। यः पठेत् सततं भक्त्या सस्वविष्णुवल्लभः। मृत्युव्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे। अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि। द्वौ मासौ बन्धनात् मुक्ति विप्रवक्तात् श्रुतं यदि। मृतवत्स्या जीववत्स्या षण्मासं श्रवणं यदि। नौकायां सङ्कटे युद्धे पठनाज्जयमाप्नुयात्। लिखित्वा स्थापयेद्गेहि नाग्निचौरभयं क्वचित्। राजस्थानि जयी नित्यं प्रसन्ना सर्वदेवता। ॐ ह्रीं ब्रह्माणि ब्रह्मलोके च वैकुण्ठे सर्वमङ्गला। इन्द्राणी अमरावत्याम् अम्बिका वरुणालये। यमालये कालरूपा कुबेरभवने शुभा। महानन्दाग्निकोणे च वायव्यां मृगवाहिनी। नैर्त्यां रक्तदन्ता च ऐशानां शूलधारिणी। पाताले वैष्णवीरूपा सिंहले देवमोहिनी। सुरसा च मणिद्वीपे लङ्कायां भद्रकालिका। रामेश्वरी सेतुबन्धे विमला पुरुषोत्तमे। विरजा औड्रदेशे च कामाक्ष्या नीलपर्वते। कालिका वङ्गदेशे च अयोध्यायां महेश्वरी। वाराणस्याम् अन्नपूर्णा गयाक्षेत्रे गयेश्वरी। कुरुक्षेत्रे भद्रकाली व्रजे कात्यायनी परा। द्वारकायां महामाया मथुरायां महेश्वरी। क्षुधा त्वं सर्वभूतानां वेला त्वं सागरस्य च। नवमी शुक्लपक्षस्य कृष्णस्यैकादशी परा। दक्षसादुहिता देवी दक्षयज्ञविनाशिनी। रामस्य जानकी त्वं हि रावणाध्वंसकारिणी। चण्डमुण्डवदे देवी रक्तबीजविनाशिनी। निशुम्भशुम्भमतिनी मधुकैटभघातिनी। विष्णुभक्तिप्रदा दुर्गा सुखदा मोक्षदा सदम्। आद्यास्तवम् इमं पुण्यं यः पठेत् सततं नरः। सर्वज्वरभयं न स्यात् सर्वव्याधिविनाशन। कोटितीर्थफलं तस्य लभते नात्र संशया। जया मे जाग्रतः पातु विजया पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गे सिंहवाहिनी। शिवदूती उग्रचण्डा प्रत्यङ्गे परमेश्वरी। विशालाक्षी महामाया कौमारी सङ्किनी शिवा। चक्रिणी जयदात्री च रणमत्ता रणप्रिया। दुर्गा जयन्ती काली च भद्रकाली महोदरी। नारसिंही च वाराही सिद्धिदात्री सुखप्रदा। भयङ्करी महारौद्री महाभयविनाशिनी। इति ब्रह्मयामले ब्रह्मा नारदसंवादे आद्यास्तोत्रं सम्पूर्णम्।